哦。Oh. श्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पता न शृण्वन् नोतिभिः सेदसादनम् प्रणो देवे सरस्वती वाजेभि वाजिमेव ते धी गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् ओन। नमो भगवते रुद्राय ॐ नमस्ते उतोत इशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या तरिषु शिवतमा शिवम् बभूवते धनुः शिवा शरव्यायातवत नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्त मया गिरिशन्ताभि चाकशी यामिशुम् गिरिशन्त हस्ते बिभर्ष्यस्तवे शिवाम् गिरित्रताम् कुरु माहि पुंसे पुरुषम् जगत् शिवे न त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगक्ष्मगुप्सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैवोऽभिषक् अहे कश्च सर्वा जम्बयन् सर्वा आश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सु मङ्गलः ये रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशागुहेण इमहे असव्यो वसर्पदिनीलग्रीभो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीलुषे मधो ये अस्य सत्त्वादोऽहम् तेभ्यो करम् नमः प्रमञ्च याश्च देहस्तहिषवः पराता भगवो धनुः स्वगुम् सहस्राक्षसदेशु ले निषेव्यशल्याणामुका शिवो नः सुमना भव धनुकपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आबुरस्य निषम् या ते हेतिर्मे दुष्टमहस्ते धनुः तयास्मान् विश्वदस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादताय धृष्टवे ऊहाभ्यामुददे नमो बाहुभ्याम् तव दन्वने परिदे अन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो य इषु दिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्भकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युम् जयाय सर्वेश्वराय शिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाम् च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पदये नमो नमः सस्पिञ्जराय त्विषीमते पतीनाम् पतये नमो नमो बब्लुषाय विव्यादिनेनाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पदये नमो नमो भवस्य हेत्यै जगताम् पदये नमो नमो रुद्राय तताविने क्षेत्राणाम् पदये नमो नमः सूताया हन्त्यायवनानाम् पदये नमो नमो रोहितायस्तपदये वृक्षाणाम् पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पदये नमो नमो भुवन्तये वारिवस्कृतायौषधीनाम् पदये नमो नम उच्चैर्घोषाय क्रन्दयते पत्नीनाम् पदये नमो नमः कृत्स्नवेताय धावते सत्त्वनाम् पदये नमः नमः सहमानाय निव्याधिन आव्यादिनीनाम् पदये नमो नमः कगुभाय निशङ्गिणे सेनानां पदये नमो नमो निशङ्गिण इषुधिमति तस्कराणां पदये नमो नमो वञ्चते परिवञ्चते सायूनां पदये नमो नमो निचेरवे नवे परिचरायाण्यानां पदये नमो नमः सृणाम् भ्यो जिगागुंसद्भ्योमुष्णतां पदये नमो नमोऽसिमद्भ्यो नक्तं चरद्य प्रकृन्तानां पदये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पदये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च भो नमो नम आदन्वानेभ्यः प्रविदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च भो नमो नमोऽस्यद्भ्यो विद्वद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः स्वभाभ्यः स्वभावदिभ्यश्च वो नमो नमो अश्वेभ्योश्वपदिभ्यश्च वो नमः

भो नमो नम गणाभ्यस्तु वृंहदेभ्यश्च भो नमो नमो गृत्सेभ्यो गृत्सपदिभ्यश्च भो नमो नमो प्राचेभ्यो रातपदिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो रतेभ्यो रथेभ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नमः सेनाभ्यः सेनानिभ्यश्च भो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयोभ्यश्वनिभ्यश्च वो नमो नमस्वभ्यश्वपदेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय जनम प्रपद्दिने च व्युक्तकेशाय जनम सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिटिभिष्टाय च नमो भीडुष्टमाय चेशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षेयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नम शीघ्र्याय च सेव्याय च नम ऊर्व्याय चावस्वन्याय च नम स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नम पूर्वाजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नम सोभ्याय च प्रतिसर्याय च नमो राम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नम श्लोक्याय चावसान्याय च नमो वन्याय च कक्षाय च श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरताय च नम शूराय चावबिन्धने च नमो भर्मिणे च वरोदिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो दृष्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेष्मते च नमस्तेक्ष्लेशवे चायुधिने च नमः स्वायुधाय च च नमः श्रुत्याय च पत्याय जनम नाट्याय च नीत्याय जनमस्ोद्याय च सरस्याय जनमो ध्याय च वैशन्ताय च कोऽप्याय चावट्याय जनमो वश्याय च वर्ष्याय चनमो मेघ्याय च विद्युत्याय जनम ईग्रियाय चाटव्याय च नमो वाद्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च ओ <laughs> So my रुद्रा चमस्ताम चारुणा चम शा च पशुपत नम उग्रा च नमो अग्रे च दूरे वहाय च नमो हंत्रे हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताय नम शंभव मोभ नम शंकराय चमयस्कराय च नम शिवा य च शिवतराय च नमस्तीर्थ्याय च कौल्याय जनम आर्याय चा वार्याय जनम प्रतरणाय चोत्तरणाय च नम आतार्याय च लाद्याय च जनम शष्पाय च च जनम सिगत्याय च प्रवाह्याय च नम हिरिण्याय च प्रभत्याय च नम किगु शिलाय च क्षयनाय जनम प्रभर्दिने च पुलस्तये च नमो गोष्ट्याय च गृह्याय च नमस्त्याय जगेत्याय नम काट्याय जग परेष्टाय च नमो हृदयाय च निवेश्याय च नम पागुंसव्याय च रजस्याय च नम शुष्क्याय च ृत्याय च नमो लोप्याय चो लप्याय च नम ऊर्व्याय च शूर्म्याय च नम पर्ण्याय च पर्णशद्याय च नमो अगुरमाणाय चाभिघते च नम आखिदते च प्रक्षिदते च नमो वक्किरिकेभ्यो देवानागम् हृदयेभ्यो नमो विक्षिणकेभ्यो नमो विचिन्वक्ेभ्यो नम आ निर्हतेभ्यो नम आमीवत्क्येभ्यः द्रापे अन्धसस्पदे दरिद्रन्नीलोहिता येषाम् पुरुषाणामेषाम् पशूनाम् मा भेर्मा रोमो येषाम् किञ्चनाममत् या ते रुद्र शिवा तनो शिवा विश्वाह भेषजे शिवा रुद्रस्य भेषजे तया नो मृड जीवसे इमागुम् रुद्राय तवसे कपर्दिने शयद्वीराय प्रभरामहे मतिम् यथा न शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृळारो रुद्रो तनोमयस्कृतिक्षयधीराय नमसा विधेमते यच्छन्तयोश्च मनुराय ये पिता तदश्याम तव रुद्र प्रणीतौ मानो महान्तमुदमानो अर्भकम् मान उक्षन्तमुदमानवुक्षितम् मानो वधे पितरम् मोद मातरम् प्रियामानस्तनुवो रुद्र रीलिषः ये मान आयुषि मानो गोषु मानो अश्वेषु रीलिषः वीरान्मानो रुद्रभामितो वधे अविष्मन्तो नमसा विधे मते आराध्ये गोघ्रभूत पूरुशग्ने शयद्वीराय सुन्नमस्मेते अस्तु रक्षाच नो अधि च देव ब्रूयदा च नः शर्म यच्छद्विवर्हाहि श्रुतम् मृगन्न रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणत्वपरि दुर्मदिरघायोः अवस्थिरा भगवद्भ्यस्तनुष्व मे त्व स्तोकायतनयाय मृणया मेढुश्च मशिव तमशिवो परमे वृक्ष आयुधम् निधाय कृत्तिम् मसा न विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम्हेतयोऽन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवत्पराचीनामुकाकृते सहस्राणि सहस्रशो ये रुद्रा अधिभूम्या देशाकुम्सहस्रयो जने मदन् वारि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अदे नीलग्रे वा श्रीकण्ठाः शर्वा अधः समाचराः नीलग्रे रुद्रा उपश्रिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रे विलोहिताः ये भूता नाम विपतयो विशिकासक्तवर्जिनः ये अन्येषु विविध्यन् पात्रेषु विमतो जनान् ये पथाम् पति रक्षय ऐलभृदाय ये तीर्थानि प्रचरन्ति सुवन्तो निशङ्गिणः त एतावन्तश्च भूयागुन्तश्च दिशो रुद्रावित स्थिरे जने तन्मसे नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये, ये दिव्य येषामतो वर्षमिषमस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचे नमस्ते नो मृणयन्तु देयम् विष्मो यश्च भो त्वेष्ठितम् भोजम् भे दधामि त्रकञयजामहे सुबन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्दनान् मृत्योर्नुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु येते सहस्रमयुदम्पाया मृत्यो मत्या यन्तवे ता यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनात्याय नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्टु हि यश्विषु सुधन्वायो विश्वस्य क्षयतिभेशजस्य यक्ष्वा महेशो मनसाय रुद्रम् नमो निर्देवमसुरन्धुवस्य अयम् मे हस्तो भगवानयम् मे भगवत्तरः अयम् मे विश्वभेषजो यगुप् शिवाभिमर्शनः ओ अग्ना विष्णु सजोष सेवा वर्धन्तु तो जुम्नवाजे विरागत वाजस्त मे प्रसवस्त मे प्रयति क्रदुस्चमे स्वरस्चमे श्लोकस्चमे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे अपारश्च मे ध्यानश्च मे शुश्च मे च म च मे वाच्य मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म मे सहश्च मयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे कर्म च मेङ्गानि च मे स्तानि च मे च मे शरीराणि च मे च माधिपत्यं च मे